श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः निःशृण्वन्नोतिभिस्सेदसाधनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ भ्रातरग्निं भ्रातरिन्द्रगं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातर्जितभगमुग्रगं हुवेम भ्रातः सोमवदरुद्रगं हुवेम वयं पुत्रमदितेर्ह्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चित् राजाचिद्ध्यं भगं वक्षेभ्यः भगप्रणेतर्भगः सत्यराजः भगेमान् धियमुतपदतन्नः भगप्रणोचने गोविरश्वैः भगप्ररवर्रवन्तः स्यामः उदेदानीं भगवन्तः स्यामः उत प्रविद्धोदमध्येहन्नः उदोदिसा भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन वयं भगवन्तः स्यामः त्वं त्वा भगः सर्वहिज्यो हविमि क्षणो भगपुरह्येताववेह समद्भरा योषसो नमन्था दधिग्रावे पशुचये पदाय अर्वाचेर्नं वसुविधं वहन्नः रसमिवाश्वाभाजिनः वहन्तुरश्वावतेर्गौमतेर्नौशासः वीरमतेर्सदमुच्छन्तु भद्राः नृतं दुहानागं विश्वतप्रवीणाः योऽयं पादस्वस्थभिः सदानः योम आग्नेर्भागिरघुं सन्तमता भागुं शुगेरशते अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते अग्निर्वापामायतनम् आयतनवान् भवते योऽग्निरायतनं वेद आयतनवान् भवते आपो वाग्निरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते असो वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतपदायतनं वेद आयतनवान् भवते आपो वा अमुष्यतपदायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमसायतनं वेद आयतनवान् भवते आपो वै चन्द्रमसायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वापामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद
पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा पामायतनम् आयतनवान् भवति तत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद सोऽप्सुनाभं प्रतिष्ठितां वेद तत्त्वेव तिष्ठते राजाधिराजाय प्रसीयसाहि नमो भयं महेश्वराय कुर्महे नमे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः सकर्मणान प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण नाकं निहितं गुहायां बिभ्राजते यतयो विशन्ति एवान्तविज्ञानसुनिश्चितार्थादुन्यासु योगात् यतयः शुद्धसत्त्वाः ये ब्रह्मलोके धुपरान्तकाले हरामृतात् परिमुच्यन्ते सर्वे सख्रं विभावं परमेश्वरोधं यत्पुण्डरीकं पुरमध्यसग्रस्तम् तत्रापि सघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्तेज प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ॐ स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ॐ मातङ्गवदना आनन्दसघना मातङ्गवदना आनन्दसघना मातङ्गवदना आनन्दसघना मातङ्गवदना आनन्दसघना महादेव शिव शम्भो नन्दन महादेव शम्भो नन्दन आनन्दवदना
Hare
शांति शांति समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।